सुप्रभातम्। तर्कभाषाकक्षां प्रति सर्वेषां हार्दं स्वागतम्। मङ्गलश्लोकं वदामः। बालोऽपि यो न्यायेन ये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्ययुक्तन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा। षोडशपदार्थेषु वयं प्रयोजनपर्यन्तं पूर्वतनकक्षायां दृष्टवन्तः। दृष्टान्तपर्यन्तम् अस्माकम् अध्ययनम् आसीत्। इदानीं सिद्धान्तः इति सिद्धान्तस्य निरूपणं करोति। प्रामाणिकत्वेन अभ्युपगतः अर्थः सिद्धान्तः। सिद्धान्तः इति यः शास्त्रे प्रसिद्धः सः एव अत्र उच्यते। प्रामाणिकत्वेन अभ्युपगतः अर्थः। प्रामाणिकत्वेन प्रामाणिकरीत्या अभ्युपगतः ज्ञातः यः अर्थः सः एव सिद्धान्तः। सः सिद्धान्तः अपि चतुर्थः इति अत्र तर्कभाषाकारः वदति। सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तश्च इति। तत्र सर्वतन्त्रसिद्धान्तः यथा धर्ममात्रसद्भावः। द्वितीयो यथा नैयायिकस्य मते मनसः इन्द्रियत्वं तद्धि समानतन्त्रे वैशेषिके सिद्धम्। तृतीयः यथा क्षित्यादिकर्तृत्वसिद्धौ कर्तुः सर्वज्ञत्वम्। चतुर्थो यथा जैमिनीयस्य नित्यानित्यविचारो भवतु अस्तु तावत् शब्दो गुणः इति। इत्येवं रूपेण सिद्धान्तः चतुर्धा विभक्तः। सिद्धान्तः चतुर्थः इति तैरुक्तम्। सर्वतन्त्रसिद्धान्तः, प्रतितन्त्रसिद्धान्तः, अधिकरणसिद्धान्तः, अभ्युपगमसिद्धान्तश्च। तत्र तन्त्रं नाम शास्त्रम् इत्यर्थः। सर्वतन्त्रं नाम सर्वेषु शास्त्रेषु यत् प्रसिद्धं सः स्वीक्रियते। सर्वतन्त्रसिद्धान्तः यथा धर्मीमात्रसद्भावः। सर्वेषु शास्त्रेषु यदङ्गीकृतमस्ति सर्वैः कीदृशं तत् कीदृशः सः सिद्धान्तः इत्युक्ते धर्मीमात्रसद्भावः। धर्मी कश्चन अस्ति इति, धर्मयुक्तः धर्मी कश्चन अस्ति इति सर्वैरपि अङ्गीक्रियते। कस्मिन्नपि शास्त्रे नास्ति इति नास्ति। सर्वेषु शास्त्रेषु धर्मी नाम कश्चन अस्ति इति अङ्गीक्रियते। एतादृशः सिद्धान्तः यः अस्ति सः सर्वतन्त्रसिद्धान्तः नाम सर्वेषु शास्त्रेषु एतत् अङ्गीक्रियते। प्रतितन्त्रसिद्धान्तः द्वितीयः प्रतितन्त्रसिद्धान्तः। यथा नैयायिकस्य मते इन्द्रियत्वम्। प्रतितन्त्रसिद्धान्तः नाम अन्यस्मिन् शास्त्रे तद् नाङ्गीक्रियते कदाचित्। यथा नैयायिकस्य मते मनसः इन्द्रियत्वम्। मनसः इन्द्रियत्वं नैयायिकैरेव अङ्गीक्रियते। कुत्रचित् अन्येषु शास्त्रेषु तद् न स्वीक्रियते। किन्तु तद्धि समानतन्त्रे वैशेषिकसिद्धम्। समानतन्त्रे वैशेषिकदर्शनं न्यायदर्शनं भू भिन्नमिति नास्ति। बहुषु अंशेषु साम्यमस्ति। तेषु तस्मिन् समानतन्त्रे वैशेषिकशास्त्रे सिद्धमस्ति मनसः इन्द्रियत्वम्। तथैव तृतीयः यथा अधिकरणसिद्धान्तः यथा क्षित्यादिकर्तृत्वसिद्धौ कर्तुः सर्वज्ञत्वम्। क्षित्यादिकं सकर्तृकं कार्यत्वात् घटवत् इति अस्ति। तत्र क्षित्यादिकर्तृत्वसिद्धौ कर्तुः सर्वज्ञत्वम्। क्षितिः सकर्तृका इति अनुमानेन साध्यते। तदनन्तरं तादृशक्षितेः कर्ता यः अस्ति सः सर्वज्ञः इति साध्यते। अतः अधिकरणसिद्धान्तः तादृशः। एकं साधयित्वा तद्वारा अन्यस्य साधनं तदेव अयमेव अधिकरणसिद्धान्तः इति उच्यते। तदनन्तरं चतुर्थः अभ्युपगमसिद्धान्तः। चतुर्थो यथा जैमिनीयस्य नित्यानित्यविचारो भवतु अस्तु तावत् शब्दो गुणः इति। अत्र अभ्युपगमः नाम अङ्गीकारः इत्यर्थः। अस्माकं मते एवमस्ति इति स्वीकरणम्। जैमिनीयस्य मीमांसकमते नित्यानित्यविचारो भवतु, शब्दः नित्यः वा अनित्यः वा इति विचारो भवतु। अस्माकं मते तु शब्दः गुणः इति, अस्तु तावत् शब्दः गुणः इति अभ्युपगमसिद्धान्तः अस्माकं मते स्वीक्रियते। इत्येवं सिद्धान्तः चतुर्था उक्तः। तदनन्तरम् अवयवनिरूपणं करोति।
अवयवाः अस्माभिः पूर्वमेव निरूपिताः सन्ति। अनुमानवाक्य एकदेशाः अवयवाः एतत् अस्माभिः पूर्वमेव पठितमस्ति। स्मरणाय सः इदानीं पुनः वदति। एतत् सर्वम् आरम्भे उक्तमस्ति। परार्थ अनुमाननिरूपणप्रसङ्गे एतत् सर्वम् उक्तमेव अस्ति। अनुमानवाक्य एकदेशाः अवयवाः नाम परार्थानुमानस्य अवयवाः ये सन्ति एकदेशाः ते अवयवाः इत्युच्यन्ते। के ते? ते च प्रतिज्ञादयः पञ्च। न्यायसूत्रम् अत्र स्मारयति। प्रतिज्ञा हेतु उदाहरण उपनय निगमनानि अवयवाः इति न्यायसूत्रं स्मारयति। के ते प्रतिज्ञादयः पञ्च? प्रतिज्ञा हेतुः उदाहरणम् उपनयः निगमनम् इति एतानि पञ्च अवयवाः परार्थानुमानस्य इति सः वदति। का नाम प्रतिज्ञा तर्हि? साध्यधर्मविशिष्ट पक्षप्रतिपादनं प्रतिज्ञा। यथा पर्वतो वह्निमान्। एतत् सर्वं वयं पूर्वमेव पठितवन्तः स्मः। पर्वतो वह्निमान् इति प्रतिज्ञा। कीदृशी सा प्रतिज्ञा? साध्यधर्मविशिष्ट पक्षप्रतिपादनं। साध्यधर्मः वह्निमत्वविशिष्ट पक्षप्रतिपादनं पर्वतप्रतिपादनं यदस्ति यत् क्रियते सा एव प्रतिज्ञा। पर्वतो वह्निमान् इति प्रतिज्ञा। पञ्चम्यन्तं तृतीयान्तं वा लिङ्गप्रतिपादकं वचनं हेतुः। हेतुः नाम कः? पञ्चम्यन्तेन अथवा तृतीयान्तेन यद् लिङ्गप्रतिपादनं क्रियते, लिङ्गं नाम हेतुः इत्येव अर्थः। प्रतिपादकं वचनं यदस्ति सः एव हेतुः। यथा धूमवत्वात् अथवा धूमवत्वेन। अत्र एकत्र पञ्चमी अस्ति, अन्यत्र तृतीया अस्ति। तदनन्तरम् उदाहरणं। सव्याप्तिकं दृष्टान्तवचनम् उदाहरणं। दृष्टान्तस्य प्रतिपादनं। सव्याप्तिकं व्याप्तिसहितः यथा दृष्टान्तः उच्यते तदेव उदाहरणमिति स्वीकुर्वन्ति। कीदृशं तदुदाहरणं? यथा यः धूमवान् सः अग्निमान् यथा महान् सम् इति उदाहरणम्। तदनन्तरम् उपनयः। पक्षे लिङ्गोपसंहारः उपनयः। तथा चायम् इति उपनयवाक्यम् इति दर्शितम्। तथा चायम् इत्युक्ते कः अर्थः? अत्र धूमवाश्च अयम्। धूमः इति अत्र लिङ्गं नाम हेतुः। पक्षे लिङ्ग उपसंहारः। पर्वते हेतोः उपसंहारः। धूमवाश्च अयम् नाम अयं पर्वतः धूमवान् इति यद्भवति सः एव उपनयः। तथा चायम् इति वाक्येन उच्यते। तदनन्तरं पक्षे साध्योपसंहारः निगमनम्। पक्षे साध्यस्य उपसंहारः एव निगमनम्। तस्मात् तथा इति प्रतिपादितं पूर्वं। कथं तस्मात् तथा इत्युक्ते तस्मादयम् अग्निमान्, तस्मादयं पर्वतः वह्निमान् इति पक्षे साध्यस्य उपसंहारः। इत्येवं प्रतिज्ञा हेतु उदाहरण उपनय निगमनानि पञ्च अवयवाः। एते च प्रतिज्ञादयः अनुमानवाक्यस्य अवयवाः इव अवयवाः। अवयवाः इत्युक्ते यथा शरीरस्य अस्माकम् अवयवाः सन्ति तथा अवयवाः इति न। अवयवाः इव अवयवाः, न तु समवायिकारणम्। समवायिकारणरूपेण अवयवाः इति न। किमर्थं तथा न अङ्गीक्रियते? शब्दस्य आकाशसमवेतत्वात्। एते सर्वे ये शब्दाः अस्माभिः प्रयुज्यन्ते प्रतिज्ञादयः ते आकाशसमवेताः। अतः एते अनुमानवाक्यस्य अवयवाः समवायिकारणमिति अस्माभिः न स्वीकरणीयम्। अवयवाः इव अवयवाः इति ज्ञातव्यम् इति तर्कभाषाकारः वदति। तदनन्तरं तर्कः इति तर्कं निरूपयति। तर्कः अनिष्टप्रसङ्गः इति तस्य लक्षणं वदति। अत्र न्यायशास्त्रे सामान्यतः अनुकूलतर्कः इति तस्य नाम उच्यते। स च सिद्धव्याप्तिकयोः धर्मयोः व्याप्य अङ्गीकारे व्यापकप्रसञ्जनरूपः। व्याप्तिः ययोः सिद्धा अस्ति, सिद्धव्याप्तिकयोः धर्मयोः व्याप्य अङ्गीकारे व्यापकप्रसञ्जनरूपः। यदि व्याप्यम् अङ्गीकृतं स्यात् व्यापकमपि तत्र उपस्थितं भवति। उदाहरणं पश्यामः चेत् स्पष्टं भवति। यद्यत्र घटः अभविष्यत् तर्हि भूतलमिव अद्राक्षम् इति तत्र तर्कस्य स्वरूपं कथयति। यद्यत्र घटः अभविष्यत् तर्हि भूतलमिव अद्राक्षम् इति तर्कस्य स्वरूपम्।
अद्रक्ष्यत् इति नाम तत्र तेषां तात्पर्यमेव भवति तत्र घटः नास्ति अतः न दृश्यते इति तात्पर्यम् यदि घटः अभविष्यत् भवत् अद्रक्ष्यत् अत्र तथा नास्ति इति तात्पर्यम् स च अयं तर्कः प्रमाणानाम् अनुग्राहकः तथा हि अत्र अन्यत् उदाहरणं ते दर्शयन्ति पर्वतोऽयं साग्निः उत अनग्निः इति सन्देहानन्तरं पर्वते वह्निरस्ति वा न वा इति सन्देहानन्तरं यदि कश्चित् मन्येत अनग्निः इति अग्निर्नास्ति इति यदि कश्चित् चिन्तयति तदा तं प्रति उच्यते यद्ययम् अनग्निः अभविष्यत् तदा अधूमोऽप्यभविष्यत् इति यदि अग्निरेव नास्ति इति भवता उच्येत तदा धूमः अपि अत्र न स्यात् अत्र धूमः अस्ति अतः अग्निरपि अस्ति इति अधूमत्वप्रसञ्जनं क्रियते यदि अनग्निः अभविष्यत् अधूमः अभविष्यत् इति अधूमत्वप्रसञ्जनं क्रियते एष एव प्रसङ्गः तर्कः उच्यते नाम विपरीतक्रमेण कथनमेव तर्कः इत्युच्यते अयञ्च अनुमानस्य विशेषोदकः एतद्द्वारा एव अस्माकम् अनुमानस्य विशेषोदनं क्रियते प्रवर्तमानस्य धूमवत्वलिङ्गक अनुमानस्य विषयम् अग्निम् अनुजानाति यत् प्रवर्तमानमस्ति धूमवत्वलिङ्गकम् अनुमानं पर्वतो अनुमानं धूमात् इति तत्रत्य विषयम् अग्निम् अनुजानाति अयं तर्कः अनग्निमत्वस्य प्रतिक्षेपात् अनग्निमत्वं यदस्ति तस्य प्रतिक्षेपः विरोधः क्रियते अतः अनुमानस्य भवति अनुग्राहकः अतः अयं तर्कः अनुमानस्य अनुग्राहकः भवति अत्र कश्चिदाः तर्कः संशये एव अन्तर्भवति इति पूर्वं यत् प्रतिपादितं प्रमाणप्रमेय इति निरूपणान्तं संशयः इति यत् प्रतिपादितं संशये एव तर्कः अन्तर्भवति इति केनचित् उक्तं कश्चिदाः तन्न एककोटिकनिश्चयितविषयत्वात् तर्कस्य तर्के संशयस्य समानता कल्पयितुं न शक्यते संशये सन्देहः एव भवति किन्तु तर्कविषये एककोटिनिश्चितविषयत्वात् एका कोटिः निश्चिता अस्ति तर्कविषये एकस्य विषये निश्चयः एव अस्ति अत्र अग्निरेव अस्ति इति निश्चयः एव अस्ति तत्र संशयः नास्ति प्रयोक्तुम् अतः एककोटिनिश्चितविषयत्वात् एका कोटिः एकः विषयः निश्चित एव अस्ति तर्के अतः तर्कः संशये अन्तर्भवति इति वक्तुं न शक्यते इति तर्कस्य निरूपणं कृतम् तदनन्तरं निर्णयः नाम कः निर्णयः अवधारणज्ञानं निश्चयज्ञानम् अवधारणं नाम निश्चयज्ञानं यदस्ति स एव निर्णयः तच्च प्रमाणानां फलं निर्णयः कथं जायते प्रमाणानां फलं प्रमाणैः यदा अस्माभिः विषयः ज्ञायते प्रत्यक्षानुमानोपमानप्रमाणैः यज्ञानं जायते अवधारणज्ञानं स एव निर्णयः इति उच्यते तदनन्तरं वादजल्पवितण्डा इति त्रिविधम् उपस्थापयति वादः जल्पः वितण्डा इति त्रिविधं भवति वादिप्रतिवादिनोः स्वपक्षनिरूपणावसरे वादः नाम कः इति चेत् तस्य लक्षणं वदति तत्त्वबुभुत्सोः कथा वादः तत्त्वबुभुत्सोः तत्त्वं यः ज्ञातुमिच्छति तत्त्वबुभुत्सा यस्य अस्ति तेन यत् प्रतिपाद्यते सा एव कथा सा या कथा प्रयुज्यते तस्याः कथायाः नाम एव वादः इति स च वादः अष्टविधः ते च न्यून अधिक अपसिद्धान्त हेत्वाभासपञ्चकम् इति अष्टौ हेत्वाभासपञ्चकम् इति पञ्चविधं तदनन्तरं न्यून अधिक अपसिद्धान्त इति अष्टविधः अयं वादः इति वदति स च अनिष्टग्रहाणाम् अधिकरणम् वादः यदा क्रियते तदा समीचीनः सिद्धान्तः प्रतिपाद्यते इति नास्ति स च अष्टनिग्रहाणाम् अधिकरणम् अग्रे वदिष्यति निग्रहस्थानम् इति वदिष्यति अग्रे अन्तिमं विषयं प्रतिपादयति
छलजातिनिग्रहस्थानानां निःश्रेय तत्त्वज्ञानां निःश्रेयसाधिगमः इति अन्ते प्रतिपादयिष्यति। अत्र अष्टनिग्रहाणि यानि सन्ति एतानि अष्टनिग्रहाणि न्यून अधिक अपसिद्धान्त हेत्वाभास पंचकम्। अष्टनिग्रहाणाम् अधिकरणं कः अधिकरणं? वादः अष्टनिग्रहाणाम् अधिकरणम्। अतः वादः समीचीनः नास्ति इत्येव एतेषां मतम्। जल्पः तर्हि कीदृशः? उभयसाधनवती विजिगीषु कथा जल्पः। उभयसाधनवती उभयपक्षस्य साधनं यत्र भवति विजिगीषु कथा, यः जयं प्राप्तुमिच्छति तादृशी या कथा भवति स एव जल्पः इत्युच्यते। सः जल्पः कीदृशः? स च यथासम्भवं परपक्षे दूषिते स्वपक्षस्थापनपर्यवसानश्च। जल्पः कीदृशः? यथा सम्भवति तथा परपक्षे दूषिते, परपक्षः दूषितः, स्वपक्षः स्थापितः, स्वपक्षस्थापनपर्यवसानश्च। स्वपक्षस्थापनं यदा भवति तथा जल्पः इति उच्यते। पर्यवसानम् अन्तिमस्थितिः पर्यवसानं भवति, स्वपक्षस्थापनं भवति, परपक्षः दूषितः भवति, एतादृशः एव जल्पः इति उच्यते। वितण्डवादः इति लोके प्रसिद्धमस्ति। सा वितण्डा का इति अत्र निरूप्यते। स्वपक्षस्थापनहीना परपक्षदूषण अवसाना वितण्डा। स्वपक्षस्थापनं न क्रियते, स्वपक्षस्थापनहीना परपक्षदूषण अवसान, परपक्षस्य दूषणमात्रं क्रियते, सा एव वितण्डा इति। नास्य वैतण्डिकस्य स्थाप्यः पक्षोऽस्ति। एतादृशवितण्डवादं यः करोति वैतण्डिकः, तस्य स्थाप्यः पक्षः इति न भवति, स्वस्य पक्षः इति न भवति, किन्तु परपक्षदूषणमेव क्रियते। एतादृश एव वितण्डा इति उच्यते। इत्येवं वादजल्पवितण्डाः त्रयः निरूपिताः। कथा इति बहुत्र उक्तमत्र। तत्त्वभूत्सव कथावादः, विजिगीषु कथा, इत्यादिकम् उक्तं। कथा नाम का इत्युक्ते तस्यापि लक्षणं वदति। नानावक्तृक पूर्वोत्तरपक्ष प्रतिपादक वाक्य संदर्भः एव कथा। कथा नाम का इत्युक्ते सः वदति नानावक्तृक, बहवः वक्तारः भवन्ति, तत्रापि वक्तृषु अपि पूर्वोत्तरपक्ष प्रतिपादक वाक्य संदर्भः। पूर्वपक्षः उत्तरपक्षः नाम सिद्धान्तः इति प्रतिपादक वाक्य संदर्भः यः भवति सा एव कथा इति उच्यते। तादृशी कथा एव वादजल्पादिकम् इति अस्माभिः ज्ञातव्यम्। इत्येवं वादजल्पवितण्डाः निरूपिताः। अत्र यदस्ति अष्टनिग्रहाणां नाम न्यून अधिक अपसिद्धान्त हेत्वाभास इति अग्रे एव इदानीम् अनुक्षणमेव निरूप्यते। इदानीम् आदौ इदानीं हेत्वाभासं निरूपयति। यत् पञ्चकम् इत्युक्तम् अष्टनिग्रहेषु पञ्चकं यदस्ति हेत्वाभासः तस्य निरूपणं करोति। एतत् सर्वं पूर्वमस्माभिः पठितमेव अस्ति अनुमानप्रकरणे, पुनः स्मारणमेव अत्र करोति। हेत्वाभासाः के ते? हेतुदोषाः। उक्तानां पक्षधर्मतादीनां मध्ये येन केनापि रूपेण हीनाः अहेतवः। पक्षधर्मतादयः उक्ताः, तत्र येन केनापि रूपेण हीनाः अहेतवः, हेतवः एव न। कीदृशाः ते हेत्वाभासाः? तेऽपि कतिपयहेतुरूपयोगात् हेतोदाभासमानाः हेत्वाभासाः। तेषोऽपि कतिपयहेतुरूपयोग, केचन हेतुसदृशाः दृश्यन्ते, हेतोदाभासमानाः, हेतुः एव दृश्यमानाः हेत्वाभासाः। कीदृशाः ते? कति सन्ति इत्युक्ते पञ्च। असिद्ध, विरुद्ध, अनैकान्तिक, प्रकरणसम, कालात्ययापदिष्ट भेद पञ्चैव इति पूर्वं यत् पठितम् अस्माभिः तदेव वदति। अत्र उदयनेन इति वदति। नैयायिकाः प्रसिद्धाः सन्ति उदयनाचार्याः, किरणावलीकाराः। तेषां वाक्यम् अत्र उदाह्रियते। व्याप्तस्य हेतोः पक्षधर्मतया प्रतीतिः सिद्धिः, तदभावः असिद्धिः इति असिद्धिलक्षणम् उक्तम्। असिद्धिलक्षणं प्रथमं स्वीकरोति, असिद्ध इति प्रथमं हेत्वाभासं स्वीकरोति। असिद्धिलक्षणं तैः उक्तं, तद्विषये किञ्चित् प्रतिपादयति।
असिद्धिलक्षणं किम् उक्तं? व्याप्तस्य हेतोः पक्षधर्मतया प्रतीतिः सिद्धिः तदभावः असिद्धिः इति लक्षणं तैरुक्तम् उदयनाचार्यैः। तद्विषये तत्प्रस्तौति। तच्च यद्यपि विरुद्धादिष्वपि सम्भवति इति साङ्कर्यं प्रतीयते। विरुद्धस्यापि एतद् लक्षणमस्ति खलु, समानमेव लक्षणं विरुद्धस्यापि। अत्र व्याप्तस्य हेतोः पक्षधर्मताया प्रतीतिः सिद्धिः तदभावः सिद्धिः इति विरुद्धेऽपि एतत् समानं लक्षणं खलु इति चेत् तथा न। तथापि यथा न साङ्कर्यं तथा उच्यते। यो हि साधने पुरः परिस्फुरति समर्थश्च दुष्टज्ञप्तौ स एव दुष्टज्ञप्तिकारणं दूषणमिति यावत् नान्यः। अत्र ज्ञप्तिः इत्युक्तं दुष्टज्ञप्तिः। ज्ञप्तिः नाम ज्ञानमित्येव अर्थः। यो हि साधने पुरः परिस्फुरति, यो हि साधने, साधनं नाम हेतुः इत्यर्थः। यो हि साधने पुरः परिस्फुरति ज्ञायते पुरतः, समर्थश्च दुष्टज्ञप्तौ, सः समर्थोऽपि दुष्टज्ञाने नाम हेतुः यः अस्ति दुष्टज्ञाने कारणं भवति, स एव दुष्टज्ञप्तिकारणं। स एव दुष्टज्ञप्तौ ज्ञानो कारणं, सः हेतुः एव कारणं। दूषणमिति यावत् नान्यः, अन्यः कोऽपि न। तेनैव परिस्फूर्तिकेन, तेनैव ज्ञानं यद्भवति दुष्टज्ञप्तेः, दुष्टज्ञानस्य पूर्तिः भवति परिस्फूर्तिः, तेन ज्ञापितायां कथापर्यवसाने जाते तदुपजीविनः अन्यस्य अनुपयोगात्। तेनैव कथापर्यवसानं जायते नाम दुष्टानुमानम् इति अस्माभिः ज्ञायते। तदुपजीविनः अन्यस्य अनुपयोगः, अन्यस्य तत्र उपयोगः नास्ति। तथा च सति यत्र विरोधः साध्यविपर्ये व्याप्त्याख्यः दुष्टज्ञप्तिकारकः स एव विरुद्धः हेत्वाभासः। अतः विरुद्धः हेत्वाभासः कः इत्युक्ते यत्र विरोधः साध्यविपर्यय व्याप्त्याख्यः, साध्यविपर्यय व्याप्तिः यत्र भवति स एव विरोधः इति विरुद्धः हेत्वाभासः उच्यते। स च दुष्टज्ञप्तिकारकः, दुष्टज्ञानकारकः। अतः विरोधस्य अनन्तरम् असिद्धेः साङ्कर्यं नास्ति, भिन्नभिन्नवयो तौ विषयौ इति प्रतिपादयति। एवं यत्र व्यभिचारादयः तथा भूताः अनेकान्तिकादयः, यत्र व्यभिचारदोषादयः सन्ति ते अनेकान्तिकाः इति उच्यन्ते। ये पुनः व्याप्तिपक्षधर्मता विशिष्टहेतुस्वरूपज्ञप्त्यभावेन पूर्वोक्ताः असिद्ध्यादयः दुष्टज्ञप्तिकारकाः दूषणानि इति यावत् पूर्वमुक्तमेव पुनः स्पष्टीकरोति। ये पुनः व्याप्तिपक्षधर्मता विशिष्टहेतुस्वरूपज्ञप्त्यभावेन, व्याप्तिपक्षधर्मता विशिष्टहेतुस्वरूपज्ञानं यदस्ति तद्यत्र नास्ति, ते पूर्वोक्ताः असिद्ध्यादयः, असिद्धि इत्यादयः दुष्टज्ञप्तिकारकाः, दुष्टज्ञानकारकाः दूषणानि इति यावत् इति उदयनाचार्यस्य मतमेव स्पष्टीकरोति। तत्र तेषां मते कोऽपि दोषः नास्ति इत्युक्त्वा असिद्धम् इदानीं निरूपयति। एतानि सर्वाणि उदाहरणानि अस्माभिः पठितान्येव सन्ति, पुनः स्मारणमेव अत्र क्रियते। असिद्धः तथा भूतः सिद्धः, एवं पूर्वोक्तः यः सिद्धः त्रिधा: आश्रयासिद्धः, स्वरूपासिद्धः, व्याप्यत्वासिद्धश्च। आश्रय स्वरूप व्याप्यत्वासिद्धभेदात्। किम् प्रथमस्य आश्रयासिद्धस्य लक्षणं? तत्र यस्य हेतोः आश्रयः नावगम्यते स आश्रयासिद्धः। यथा गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् इत्यपि अनुमानम् अस्माभिः पठितमेव अस्ति। अत्र गगनारविन्दम् आश्रयः, गगनकुसुमम् आश्रयः तस्य नास्ति एव, गगनकुसुमम् इति किमपि नास्ति। अतः आश्रयासिद्धः अत्र दोषः। अयमपि आश्रयासिद्धः। कः? घटः अनित्यः कार्यत्वात् पटवत्। घटः अनित्यः कार्यत्वात् पटवत्। अत्र सः आक्षेपं करोति, ननु अत्र आश्रयस्य घटस्य सत्त्वात् आश्रयासिद्धिः न। आश्रयः घटः भवतां पूर्वतन उदाहरणे गगनारविन्दे कदापि नास्ति, किन्तु अस्मिन् अनुमाने घटः अनित्यः इत्यत्र घटेन घटस्य अनित्यत्वं साधयितुं न शक्यते, किन्तु घटः तु अस्ति एव, घटः आश्रयः नास्ति इति वक्तुं कथं शक्यते? अन्यत्र आश्रयस्य घटस्य सत्त्वात् आश्रयसिद्धिः कथम्?
इति चेत् सः वदति आश्रयसिद्धिः न भवति, सिद्धसाधनं तु भवति इति पूर्वपक्षी वदति। सिद्धसाधनं तु स्यात्, सिद्धस्य घटस्य अनित्यत्वस्य साधना इति चेत् नैव। सिद्धस्य घटस्य साधनं क्रियते, अतः सिद्धसाधनं दोषः इति स्वीकुर्मः, असिद्धिदोषस्तु नास्ति इति चेत् नैव, तथा वक्तुं न शक्यते। न हि स्वरूपेण कश्चित् आश्रयः भवति अनुमानस्य, किन्तु सन्दिग्धत्वेन एव। अनुमानं कदा भवति? संदिग्धता यदा भवति, संदिग्धं यदा भवति तदा एव अनुमानं क्रियते। स्वरूपेण कश्चित् आश्रयः भवति अनुमानस्य इति न। यथा उक्तं, नानुपलब्धे न निर्णीते अपि तु संदिग्धे न्यायः प्रवर्तते इति एतद् वाक्यं कोऽपि पूर्वमस्माभिः पठितम्। अनुपलब्धे न, निर्णीते न, अपि तु संदिग्धे न्यायः प्रवर्तते। यदि किमपि वस्तु न उपलभ्यते तर्हि न्यायः न प्रवर्तते, अथवा निर्णयः नास्ति चेदपि न्यायः प्रवर्तते इति न। निर्णये कृते न्यायः पुनः न प्रवर्तते, अनुमानं न प्रवर्तते। कदा प्रवर्तते अनुमानं? संदिग्धे सत्येव न्यायः प्रवर्तते। नाम न्यायः इत्यस्य पञ्चावयववाक्यम् इति अर्थः, परार्थानुमानम् इति। अत्र च न च घटे अनित्यत्वसन्देहः अस्ति। घटे अनित्यत्वस्य सन्देहः अस्माकं नास्त्येव, अनित्यत्वस्य निश्चितत्वात्। घटः अनित्यः इति वयं जानीमः एव, घटः नित्यः नास्ति। अतः अनित्यत्वसन्देहः यदि अस्ति तर्हि अनुमानं करणीयं। घटस्य अनित्यत्वं निश्चितमेव, अतः एतदर्थम् अनुमानस्य आवश्यकता नास्ति। तेन यद्यपि स्वरूपेण घटो विद्यते तथापि अनित्यत्वसन्देहः अभावात् न आश्रयः इति आश्रयसिद्ध एव हेतुः। अतः अत्र स्वरूपेण घटः अस्ति चेदपि अनित्यत्वसन्देहः नास्ति इत्यतः अयम् आश्रयः एव नास्ति इति स्वीक्रियते। अतः अयं हेतुः आश्रयसिद्धः एव इति एते वदन्ति। तदनन्तरम् अग्रिमम् असिद्धं निरूपयति। स्वरूपासिद्धः निरूप्यते। स्वरूपासिद्धः स्वरूपासिद्धश्चौच्यते यः हेतुः आश्रये नावगम्यते। यथा सामान्यमनित्यं कृतकत्वात् इति। सामान्यम् अनित्यं कृतकत्वात् इति। सामान्यं अतिः अनित्यं कृतकत्वात् इति अयं स्वरूपासिद्धः। कृतकत्वं हेतुः आश्रये सामान्ये नैव अस्ति। कृतकत्वम् इति यः हेतुः अस्ति, अनित्यत्वम् इति वा कृतकत्वम् इति यदस्ति, सः हेतुः आश्रये सामान्ये नास्ति। जातिः नित्या, अतः तत्र कृतकत्वं वक्तुं न शक्यते। अतः स्वरूपासिद्धः, अत्र व्याप्तिरेव असिद्धा। भागासिद्धोऽपि स्वरूपासिद्धः एव। भागासिद्धः इति नूतनमेकम् एते वदन्ति। भागासिद्धः अपि स्वरूपासिद्धः एव। कथं भागासिद्धः इति? यथा पृथिव्यादयः चत्वारः परमाणवः अनित्याः गन्धवत्वात्। गन्धवत्वं हेतुः पक्षीकृतेषु सर्वेषु नास्ति, पृथिवी मात्र वर्तित्वात्। अत एव भागे स्वरूपासिद्धः। अत्र अनुमानम् अन्यत् करोति। पृथिव्यादयः चत्वारः, पृथिव्यः तेजो वायवः चत्वारः परमाणवः नित्याः गन्धवत्वात् इति हेतुः दर्श्यते। पृथिव्यादयः चत्वारः परमाणवः अनित्याः। वस्तुतः तत्र परमाणूनाम् अनित्यत्वमेव वक्तुं न शक्यते, तथापि सः गन्धवत्वेन रूपेण साधयितुम् इच्छति। गन्धवत्वमपि पृथिव्यामेव अस्ति, न तु जले वा तेजसि वा आकाशे वा गन्धवत्वं नास्ति। अतः गन्धवत्वं हेतुः पक्षीकृतेषु सर्वेषु नास्ति, पृथिवी मात्र वर्तित्वात्। अतः भागे एकस्मिन् भागे स्वरूपासिद्धः इति भागासिद्धिं निरूपयति। तथा इतोपि स्वरूपासिद्धिं निरूपयति। इतोपि बहुविधाः स्वरूपासिद्धयः सन्ति। विशेषणासिद्ध, विशेष्यासिद्ध, असमर्थविशेषणासिद्ध, असमर्थविशेष्यासिद्धादयः स्वरूपासिद्धभेदाः इति निरूपयति। एतादृशाः अपि स्वरूपासिद्धभेदाः सन्ति। तत्र विशेषणासिद्धो यथा शब्दः नित्यः द्रव्यत्वे सत्यस्पर्शवत् इत्यनुमानं कुर्वन्ति। सत्यस्पर्शत्वात् इति हेतुं दर्शयन्ति। सत्यस्पर्शत्वात् इति
अत्र द्रव्यत्वविशिष्ट अस्पर्शत्वं हेतुः न अस्पर्शत्वं मात्रम्। शब्दे द्रव्यत्वं नास्ति तस्य गुणत्वात् अतः विशेषणा सिद्धिः। अत्र विशेषणा सिद्धः कथं दर्श्यते इत्युक्ते किम् अनुमानं कृतं? शब्दः नित्यः द्रव्यत्वे सति अस्पर्शत्वात् इति अनुमानं कृतम्। अस्पर्शत्वं हेतुः दर्शितः। अत्र द्रव्यत्वे सति इति विशेषणं दत्तम्। द्रव्यत्वे सति इति यद् विशेषणं दत्तं तद् विशेषणम् असिद्धम् इति अत्र निरूप्यते। तदेव अत्र वदति। अत्र द्रव्यत्वविशिष्ट अस्पर्शत्वं हेतुः न अस्पर्शत्वं मात्रम्। अत्र हेतुः कः उक्तः? अस्पर्शत्वात् इति केवलः हेतुः न उक्तः। द्रव्यत्वे सति अस्पर्शत्वात् इत्युक्तम्। तदेव सः वदति। अत्र द्रव्यत्वविशिष्ट अस्पर्शत्वं हेतुः न तु अस्पर्शत्वं मात्रम्। शब्दे द्रव्यत्वं नास्ति। शब्दः यः अस्ति, शब्दः गुणः, तस्मिन् द्रव्यत्वं नास्ति तस्य गुणत्वात् अतः विशेषणः सिद्धः। शब्दे द्रव्यत्वमेव नास्ति इत्यतः इदं विशेषणं यद् दत्तं द्रव्यत्वे सति इति तदेव असिद्धम्। न च असति विशेषणे द्रव्यत्वे तद् विशिष्टस्पर्शत्वमस्ति विशेषण इति वक्तुं न शक्यते। तदा पूर्वपक्षी पुनः वदति द्रव्यत्वे सति इति मास्तु, अस्पर्शत्वं तु अस्ति खलु तत्र शब्दे, तत् साधयामः इति चेत् सः वदति न च असति विशेषणे द्रव्यत्वे तद् विशिष्टस्पर्शत्वमपि अस्ति इति वक्तुं न शक्यते। द्रव्यत्वं तत्र नास्ति। अस्तु, द्रव्यत्वं नास्ति चेत् समग्रं खलु तत्र स्वीकरणीयं। द्रव्यत्वे सति अस्पर्शत्वात् इति एकं विशेषणं नास्ति चेत् विशिष्टं नास्ति इत्येव अङ्गीक्रियते। विशेषणस्य अभावे विशिष्टस्य प्रभावात् विशेषणं नास्ति इति चेत् विशिष्टमेव नास्ति इति अङ्गीक्रियते। यथा तत्र उदाहरणं दर्शयति। यथा दण्डमात्रा अभावे पुरुष अभावे वा दण्डविशिष्टपुरुषस्य अभावः इति उच्यते। कश्चन दण्डीपुरुषः इति वदामः। दण्डीपुरुषः इति कथनानन्तरं तस्य दण्डः नास्ति तस्य हस्ते, तदापि दण्डीपुरुषः इति वयं वक्तुं न शक्नुमः। अथवा केवलं दण्डः अस्ति, पुरुषः नास्ति, तदापि वयं दण्डविशिष्टपुरुषः अस्ति दण्डीपुरुषः इति वक्तुं न शक्नुमः। यथा तत्र विशेषणं वा विशेष्यं वा नास्ति। अतः विशेषणं नास्ति चेत् अथवा विशेष्यं नास्ति चेत् विशिष्टं नास्ति इत्येव वक्तव्यम्। अत्रापि तथैव द्रव्यत्वं नास्ति चेत् अपि केवलम् अस्पर्शत्वम् इति वक्तुं न शक्यते। अतः द्रव्यत्वे सति अस्पर्शत्वम् इति विशिष्टमेव अत्र हेतुः। अतः एतादृशं विशेषणासिद्धम् इति कथ्यते। विशेष्यासिद्धो यथा। विशेष्यासिद्धः कीदृशः? शब्दः नित्यः अस्पर्शत्वे सति द्रव्यत्वात् इति। तदेव विपरीतम् अत्र वदति। अत्र विशेष्याभावे विशिष्टहेतुर्नास्ति पूर्ववत्। यथा पूर्वमुक्तम्, एकं तत्र विशेष्यं नास्ति चेत् विशिष्टहेतुरपि न भवति। यथा पूर्वं दर्शितं तथैव। किम् अनुमानं? शब्दः नित्यः अस्पर्शत्वे सति द्रव्यत्वात्। शब्दः नित्यः कथम्? अस्पर्शत्वे सति द्रव्यत्वात् इत्यनुमानम्। अत्र द्रव्यत्वम् इति यः हेतुः अस्ति, विशेष्यं यदस्ति द्रव्यत्वरूपः हेतुः, सः न सम्भवति, विशेष्य अभावः अस्ति। यतः शब्दः द्रव्यं न, शब्दः गुणः। अतः विशेष्यासिद्धः, विशेष्यं यदस्ति द्रव्यत्वं तदत्र असिद्धम् इति विशेष्यासिद्धः। तदनन्तरम् असमर्थविशेषणासिद्धं वदति। असमर्थविशेषणासिद्धो यथा। शब्दः नित्यः गुणत्वे सति अकारणत्वात् इति असमर्थविशेषणासिद्धः। शब्दः नित्यः गुणत्वे सति अकारणत्वात् इति असमर्थविशेषणम् अत्र अस्ति। गुणत्वे सति इति अत्र गुणत्वस्य विशेषणस्य न किञ्चित् सामर्थ्यमस्ति। गुणत्वे सति, गुणत्वम् अत्र विशेषणं, गुणत्वस्य विशेषणस्य न किञ्चित् सामर्थ्यमस्ति। विशेष्यस्य
अकारणत्वस्यैव नित्यत्वसाधनसामर्थ्यात् हेतोः असमर्थविशेषणत्वम्। अत्र शब्दस्य नित्यत्वं साधनीयं चेत् अकारणत्वम् इति एकेनैव विशेष्यस्य अकारणत्वस्यैव नित्यत्वसाधनसामर्थ्यात् हेतोः असमर्थविशेषणत्वम्। नित्यत्वं कथं साधयितुं शक्यते? कस्यापि कारणं नास्ति, अकारणत्वमस्ति शब्दे, अतः शब्दः अकारणम् इति हेतुद्वारा एव नित्यत्वं साधयितुं शक्यते। पुनः तत्र गुणत्वे सति इति विशेषणस्य आवश्यकता नास्ति। अतः एतादृशं स्थलमेव असमर्थविशेषणम् इति उच्यते। ननु विशेषणं तत्र पूर्वपक्षी पुनः पृच्छति, ननु विशेषणं गुणत्वं शब्दे अस्ति एव। तत्र गुणत्वे सति इति भवद्भिः यदुक्तं विशेषणं तच्च गुणत्वं शब्दे अस्ति एव। शब्दः गुणः खलु, अतः तद्विशेषणं गुणत्वं शब्दे अस्ति, कथं विशेषणाभावः इति कश्चित् पृच्छति। शब्दे गुणत्वम् अस्ति, अतः विशेषणं नास्ति, गुणत्वं नास्ति इति कथं वदन्ति इति चेत् सत्यम्। अस्त्येव गुणत्वं, गुणत्वम् अस्ति, अङ्गीकुर्मः, किन्तु तद्विशेषणं न तद्विशेषणं। तदेवं हेतोः विशेषणं यद् अन्वयच्छेदेन प्रयोजनवत्। यद् हेतोः विशेषणमस्ति तद् अन्वयच्छेदेन प्रयोजनवत्। यदन्यव्यवच्छेदेन, अन्यस्य व्यवच्छेदः क्रियते, निषेधः क्रियते। हेतोः यदि विशेषणं दीयते तेन विशेषणेन अन्यस्य व्यवच्छेदः करणीयः, तदेव तस्य प्रयोजनम्। अन्यस्य निषेधः करणीयः। किन्तु गुणत्वं तु यदत्र उक्तं गुणत्वे सति कारणत्वात् इति, यद् गुणत्वम् उक्तं विशेषणरूपं तद् निष्प्रयोजनं। गुणत्वं तु निष्प्रयोजनम्, अतः उक्तम् असमर्थम् इति। अत एव असमर्थविशेषणम् इति उक्तं, तस्य किमपि प्रयोजनं नास्ति। हेतोः विशेषणं चेत् अन्यव्यवच्छेदं कुर्यात्, निषेधं कुर्यात्, तदेव तत् प्रयोजनं भवति। अत्र तु एतद् निष्प्रयोजनम् इत्यतः असमर्थविशेषणम् इति उक्तम्। असमर्थविशेषण असिद्धा इति। असमर्थविशेष्यासिद्धमपि निरूपयति। असमर्थविशेष्यासिद्धो यथा तत्रैव तद्व्यत्ययेन प्रयोगः। कथं? शब्दः नित्यः अकारणत्वे सति गुणत्वात् इति। अत्र विशेषणमात्रस्य नित्यत्वसाधने समर्थात् विशेषणं विशेष्यम् असमर्थम्। अकारणत्वे सति गुणत्वात् इति हेतुः उक्तः। तत्र शब्दः नित्यः, शब्दः अनित्यः। शब्दस्य यदा अनित्यत्वं साधनीयं, कथं साधयितुं शक्यते? शब्दः गुणः इत्यतः सः अनित्यः इति गुणत्वेन हेतुना एव शब्दस्य अनित्यत्वं साधयितुं शक्यते। अतः पुनः अकारणत्वे सति इति विशेषणमात्रस्य नित्यत्वसाधने समर्थात्। यथा पूर्वमपि उक्तं, शब्दः नित्यः अकारणत्वे सति गुणत्वात् इति। अत्र नित्यत्वसाधनम् अकारणत्वेन एव कर्तुं शक्यते। शब्दः नित्यः। कथं शब्दः नित्यः? अकारणत्वं। शब्दः कस्यापि कारणं नास्ति, सः इत्यनेन एव नित्यत्वं साधयितुं शक्यते। पुनः गुणत्वात् इति विशेष्यस्य आवश्यकता नास्ति। अत्र विशेषणमात्रस्य नित्यत्वसाधने समर्थात्। विशेषणमात्रं यदस्ति अकारणत्वे सति इति, नाम अकारणत्वम् इति विशेषणमेव नित्यत्वसाधने समर्थमस्ति। पुनः तत्र गुणत्वात् इति आवश्यकता नास्ति विशेष्यस्य। विशेष्यम् असमर्थम्, शेषं पूर्ववत्। अन्यत् सर्वं यत् प्रतिपादितं तत्सर्वं पूर्ववत्। इत्येवम् असमर्थविशेष्यासिद्धः, असमर्थविशेषणासिद्धः, विशेष्यासिद्धः, विशेषणासिद्धः इति स्वरूपासिद्धभेदाः एतावता दर्शिताः। तदनन्तरं व्याप्यत्वासिद्धस्य उदाहरणं वदति। व्याप्यत्वासिद्धः अपि पूर्वं दृष्टः। एतद्विषये अस्माकं कडेपि महती चर्चा प्रवृत्ता अस्ति। पुनः वयं स्मर्तुं शक्नुमः। व्याप्यत्वासिद्धस्तु स उच्यते यत्र हेतोः व्याप्तिः नावगम्यते। व्याप्यत्वसिद्धः कुत्र वक्तुं शक्यते? कः दोषः व्याप्यत्वसिद्धः?
यत्र हेतोः व्याप्तिः नावगम्यते सः व्याप्यत्वसिद्धः। सद्विविधः। एकः साध्येन असहचरितः, अपरः सोपाधिकसाध्यसम्बन्धः। साध्येन असहचरितः एकः, अपरः सोपाधिकसाध्यसम्बन्धः। सोपाधिको हेतुः व्याप्यत्वसिद्धः इति प्रसिद्धमस्ति। एकः प्रथमः कीदृशः? साध्येन असहचरितः यः अस्ति सः व्याप्यत्वसिद्धः। नाम हेतोः व्याप्तिः नावगता, नाम हेतुसाध्ययोः असहचरितत्वं यत्र अस्ति तदेव व्याप्यत्वसिद्धम्। प्रथमो तावत् नाम साध्येन असहचरितं। कीदृशं तत्? यत् सत् तत् क्षणिकं यथा जलधरः संश्च विवादास्पदीभूतः शब्दादिः इति अनुमानम्। यत् सत् तत् क्षणिकं यथा जलधरः संश्च विवादास्पदीभूतः शब्दादिः इति। अत्र शब्दादिः पक्षः। क्षणिकत्वं साध्यं, सत्त्वं हेतुः। नास्य हेतोः क्षणिकत्वेन सह व्याप्तौ प्रमाणमस्ति। अत्र शब्दादिः पक्षः। अग्रे उक्तम् अत्र शब्दादिः इति। अयं पक्षः क्षणिकत्वं हेतुः। यत् सत् क्षणिकत्वं तत् क्षणिकम् इति क्षणिकत्वं साधनीयं, क्षणिकत्वं साध्यं। सत्त्वं हेतुः। सन् इति यः सत्पदार्थः अस्ति सः हेतुः। नास्य हेतोः यः सन् भवति, यत् सत् भवति तस्य क्षणिकत्वेन सह व्याप्तौ प्रमाणं किमपि नास्ति। यत् सत् अस्ति, सत्पदार्थः यः अस्ति सः क्षणिकः इत्यत्र किमपि प्रमाणं नास्ति। अतः साध्येन असहचरितत्वमेव हेतोः। अतः इदमनुमानं व्याप्यत्वसिद्धम्। अयं हेतुः व्याप्यत्वसिद्धः इति उच्यते। तदनन्तरम् अपरः सोपाधिकसाध्यसम्बन्धः। सोपाधिको हेतुः व्याप्यत्वसिद्धः। एतदपि अस्माभिः पूर्वं पठितं। पुनः अत्र स्मरणमेव कुर्मः। इदानीम् उपाधिसहितः व्याप्यत्वसिद्धः प्रदर्श्यते। तद्यथा श्यामोऽयं मैत्रीतनयः मैत्रीतनयत्वात् इत्यनुमानम्। अत्र उपाधिसहितः व्याप्यत्वसिद्धः। श्यामोऽयम्, अयं श्यामः, मैत्रीतनयः, मैत्री इत्यस्य तनयः, मैत्रीतनयत्वात् इति अनुमानं क्रियते। हेतुः अपि स एव, साध्यमपि तदेव। मैत्रीतनयत्वेन श्यामत्वं साध्यते। अत्र अयं मैत्रीतनयः श्यामः इति मैत्रीतनयत्वं गृहीत्वा श्यामत्वं साध्यते। अत्र श्यामत्वं साध्यं। न च मैत्रीतनयत्वं श्यामत्वे प्रयोजकम्। मैत्रीतनयः श्यामवर्णयुक्तः इति सत्यं, किन्तु मैत्रीतनयः इति कारणात् सः श्यामः इति वक्तुं न शक्यते। किं तत्र प्रयोजकं? किं? शाकाद्याहार एव। शाकाद्याहारं स्वीकृतवान् इत्यतः सः श्यामः जातः, न तु मैत्रीतनयः इत्यतः। पूर्वमपि अस्माभिः पठितं। प्रयोजकश्च उपाधिः इत्युच्यते। उपाधिः कः? प्रयोजकः उच्यते। अतः मैत्रीतनयत्वस्य श्यामत्वेन सम्बन्धे शाकाद्याहारपरिणामः उपाधिः। अत्र प्रयोजकः कः? श्यामत्वस्य प्रयोजकं किं? शाकाद्याहार एव, न तु मैत्रीतनयत्वम्। मैत्रीतनयत्वस्य श्यामत्वेन सम्बन्धे शाकाद्याहारपरिणामः एव उपाधिः, तदेव प्रयोजकः। यथा अग्नेः धूमसम्बन्धे आर्द्रेन्दनसंयोगः। आर्द्र इन्धनसंयोगः यदा भवति अग्नेः तदा धूमः उत्पद्यते। अत्र धूमसम्बन्धे कः उपाधिः इत्युक्ते आर्द्र इन्धनसंयोगः एव उपाधिः। अतः उपाधिसम्बन्धात् व्याप्तिर्नास्ति इति व्याप्यत्वसिद्धोऽयं मैत्रीतनयत्वं हेतुः। अतः अयं मैत्रीतनयत्वात् इति यः हेतुः अस्ति सः व्याप्यत्वसिद्धः। किमर्थम्? उपाधिसम्बन्धात्। उपाधिसम्बन्धात् व्याप्तिः नास्ति इति व्याप्यत्वसिद्धः अयं हेतुः। अयं हेतुः मैत्रीतनयत्वरूपहेतुः व्याप्यत्वसिद्धः। अपरः व्याप्यत्वसिद्धः अपि अस्ति। एतदपि पूर्वम् अस्माभिः पठितं। यथा क्रत्वन्तरवर्तिनी हिंसा अधर्मसाधनं हिंसात्वात् क्रतुबाह्यहिंसावत्।
एतद्विषयेपि महती चर्चा प्रवृत्ता अस्ति। सर्वं भवन्तः जानन्ति एव। अत्र हिंसात्वं न अधर्मप्रयोजकं किन्तु निषिद्धत्वम्। अत्र अनुमानं किमस्ति? कर्त्वन्तरवर्तिनी हिंसा अधर्मसाधनं हिंसात्वात् कर्तुबाह्यहिंसावत् इति एतत् अनुमानं तैः क्रियते। अत्र अस्माभिः विषयः अवगन्तव्यः। कश्चित् पूर्वपक्षी एतद् अनुमानं करोति, कर्त्वन्तर्वर्तिनी हिंसा अधर्मसाधनं हिंसात्वात् कर्तुबाह्यहिंसावत् इति। वस्तुतः कर्त्वन्तर्वर्तिनी या हिंसा सा अधर्मसाधनं न। कर्तौ या हिंसा क्रियते सा अधर्मं न साधयति। अतः एतत् अनुमानमेव समीचीनं नास्ति। एतत् पूर्वपक्षिणः अनुमानम् इत्यतः अत्र व्याप्यत्वसिद्धः दर्श्यते। तत् कथमिति वयं पूर्वं दृष्टवन्तः एव स्मः, पुनः अत्र स्मार्यते। कर्त्वन्तरवर्तिनी हिंसा अधर्मसाधनं। किमर्थम् अधर्मसाधनं? हिंसात्वात्। सा हिंसा अस्ति, अतः अधर्मसाधनं। कर्तुबाह्यहिंसावत्। कर्तुबाह्यहिंसा या क्रियते, यागं विहाय यत्र हिंसा क्रियते, सा हिंसा अधर्मसाधनम्। अतः अत्रापि हिंसा अस्ति, अतः एषा हिंसापि अधर्मसाधनम् इत्युक्ते तथा वक्तुं न शक्यते। तदेव अत्र वदति। अत्र हिंसात्वं न अधर्मप्रयोजकम्। अत्र हिंसात्वं यदस्ति, कर्त्वन्तरवर्ती हिंसात्वं यदस्ति, तद् अधर्मप्रयोजकं न। तर्हि किम् अधर्मप्रयोजकं? निषिद्धत्वम्। कर्तुबाह्यहिंसाविषये यागं विहाय यत्र हिंसा क्रियते तादृशहिंसायाः निषेधः कृतः अस्ति। अतः अत्र प्रयोजकं किम् अधर्मस्य इत्युक्ते निषिद्धत्वमेव प्रयोजकम्। उपाधिरिति पूर्वमेव उपवादितत्वात् व्याप्यत्वसिद्धोऽयं हेतुः। उपाधिः इति पूर्वमेव प्रतिपादितमस्ति, अतः अयं हेतुः व्याप्यत्वसिद्धः। तदा सः पूर्वपक्षी पुनः पृच्छति, अस्तु भोः, उपाधिः सर्वं सत्यं, किन्तु उपाधिलक्षणं किं भवतां मते? साधन अव्यापकत्वे सति साध्यव्यापकत्वं खलु उपाधेः लक्षणं। तच्च निषिद्धत्वे नास्ति। तत् कथं निषिद्धत्वम् उपाधिः इति भवन्तः वदन्ति? भवतामेव मते किं लक्षणं? साधन अव्यापकत्वे सति साध्यव्यापकः उपाधिः। निषिद्धत्वे तद् लक्षणं नास्ति खलु इति चेन्न तथा वक्तुं न शक्यते। निषिद्धत्वेपि तद् लक्षणसत्त्वात्। निषिद्धत्वेपि एतत् लक्षणमस्ति, साधन अव्यापकत्वे सति साध्यव्यापकत्वं। कथं लक्षणमस्ति इत्युक्ते तद् निरूपयति। यत्र यत्र अधर्मत्वं तत्र तत्र निषिद्धत्वम् इति साध्यस्य व्यापकं निषिद्धत्वम्। अत्र किं साध्यमत्र? अधर्मसाधनम् इति साध्यनिर्देशः। साध्यं किं तत्र? अधर्मत्वं साध्यम्। यत्र यत्र अधर्मत्वं तत्र तत्र निषिद्धत्वम् इति साध्यस्य व्यापकं निषिद्धत्वम्। तथैव न च यत्र यत्र हिंसात्वं तत्र तत्र निषिद्धत्वं कर्त्वङ्गहिंसायां व्यभिचारादिति साधन अव्यापकं च। अत्र प्रथमेन वाक्येन साध्यव्यापकत्वम् उक्तम्। यत्र यत्र अधर्मत्वम् अस्ति तत्र तत्र निषिद्धत्वम् अस्ति इति लोके अस्माभिः ज्ञातमेव। सामान्यतः यत्र निषेधः कृतः अस्ति निषेधेन एव ज्ञायते तत्र अधर्मः साध्यते इति। तथैव इदानीं द्वितीयेन वाक्येन, प्रथमवाक्येन साध्यव्यापकत्वं वदति, द्वितीयवाक्येन साधन अव्यापकत्वं वदति। न च यत्र यत्र हिंसात्वं तत्र तत्र निषिद्धत्वम्। यत्र यत्र हिंसात्वम् उक्तं बहिः कर्तु बाह्यहिंसादिषु तत्र तत्र निषिद्धत्वम् अस्ति। कर्त्वङ्गहिंसायां व्यभिचारात् इति साधनाव्यापकं च। कर्त्वङ्गहिंसायां व्यभिचारात् इति। कर्त्वन्तर्वर्तिनी हिंसायां तत्र निषिद्धत्वं नास्ति, अतः साधन अव्यापकम्। साधनं यदस्ति हिंसात्वं, तच्च हिंसात्वं कर्त्वन्तर्गत हिंसायां नास्ति। नाम तत्र निषिद्धत्वं नास्ति, तादृशहिंसायाः निषिद्धत्वं नास्ति, अतः साधन अव्यापकत्वम् आगतम्। इत्येवम् अत्र साधन अव्यापकत्वे सति साध्यव्यापकत्व उपाधिलक्षणमपि निषिद्धत्वे सम्भवति, अतः सोपाधिकत्वात् अयं हेतुः
व्याप्यत्वासिद्धः हिंसात्वात् इत्ययं हेतुः व्याप्यत्वासिद्धः अतः एतत् अनुमानमेव कर्तुं न शक्यते इत्येवं तदेवं त्रिविधः असिद्धः प्रदर्शितः त्रिविधः असिद्धः अपि एतावता प्रदर्शितः तदनन्तरं विरुद्धः इति अग्रिमं हेत्वाभासं निरूपयति अग्रिमकक्षायां सोमवासरे वयम् एतत् पश्यामः बालोऽपि यो न्यायेन ये प्रवेशम् अल्पेन वाञ्छत्यलसश्रुतेन संक्षिप्य युक्त्यन्विततर्कभाषा प्रकाश्यते तस्य कृते मयेषा सर्वेभ्यः धन्यवादाः शुभदिनम्